अन्वहमासां विद्वनान्यन्वोषधीरनुपर्वतासः अन्वेन्द्रकुं रोदसी वावसाने अन्वापो अजिहतजायमानम् अनुतेताय मह इन्द्रियाय सत्राते विश्वमनुवृत्रहत्ये अनुक्षत्रमनुसहो विजत्रेन्द्रदेवेभिर्णुते निषह्ये इन्द्राणी मासुनारुषु सुपत्तिमहमश्रवम् नह्यस्यापरम् च न चरसामरते पतिः नाहमिन्द्राणिरारणसख्युर्वृषाकपेर्ऋते यस्येदमप्यगम् हविः प्रियम् देवेषु गच्छति यो जात एव प्रथमो मनस्वान् देवो देवान् क्रतुना पर्यभूषत् यस्य सुष्माद्रोदसी अभ्यसेताम् ब्रह्मस्य मह्ना स जनास इन्द्रः आते मह इन्द्रोऽत्युग्रसमन्यवो यत्समरन्तसेनाः पतादिविद्यन्नर्यस्य बाहुवोन्माते मनो विष्पद्रिघग्विचारीः मानोमर्धीराभरादद्धितन्नः प्रदासुषेदातवे भूरि यत्ते नव्ये शस्ते अस्मिन्तमुखे प्रब्रवाम वयमिन्द्रस्तुवन्तः आगोभरमाकिरे तत्परिष्ठात् विद्माहि त्वा वसुपतिम् वसूनाम् इन्द्रयत्ते माहिनन्दत्रमस्त्यस्मभ्यन्तद्धर्यश्वप्रयन्धि प्रातारकम् हवामह इन्द्रमाहविषा वयम् उभाहि हस्ता वसुना वृणस्वा प्रयच्छ दक्षिणादोतसव्यात् प्रदाता वज्रे वृषभस्तु राजाच्छुष्मी राजा वृत्रः सोमपावा अस्मिन् यज्ञे बर्हिष्यानि सद्याथा भवयितमानाय संयोः इन्द्रः सुत्रामा स्वभागम् अवोभिः सुमृडेको भवतु विश्ववेदाः बाधताम् द्वेषो अभयम् कृणोतु सुवीर्यस्य पतयस्याम तस्य वयगुम् सुमतो यज्ञयस्यापि भद्रे सौमनसे स्याम स्वसुत्रामा स्वभागम् इन्द्रो अस्मे आराच्यद्वेषः सनतुर्ययोतु रेवतीर्णः सधमाव इन्द्रे सन्तु विवाजाः क्षुमन्तो याभिर्मदेम प्रोष्वस्मै पुरो रथमिन्द्राय शूषमर्चत अभीके चिदुलोककृत्सङ्गे समत्सुवृत्तः अस्माकम् बोधिचोदिता न भन्तामन्यकेषाम् जाका अभिधन्वसु। ॐ अनुमते पुरोडाशमष्टाकपालम् निर्वपति धेनुर्दक्षिणाय प्रत्यञ्चशम्यायावशीयन्ते तन्नैरृतमेककपालम् कृष्णम् वासः कृष्णतोषम् दक्षिणावेहि स्वाहाहुतिम् जुषाणेशते निर्ऋते भागो भूते हविष्मद्यसि मुञ्चे मम ब्रह्मदस्वाहा नमो इदम् चकारादित्यम् चरम् निर्वपति वरो दक्षिणाग्नावैष्णवमेकादशकपालम् वामनो बहि दक्षिणाग्ने सोमीयमेकादशकपालकम् हिरण्यम् दक्षिण इन्द्रमेकादशकपालमृषभो बहि दक्षिणाग्नेयमष्टाकपालमैन्द्रम् दक्षिणभो बहि दक्षिणैन्द्राग्नम् द्वादशकपालम् वैश्वदेवम् चरम् प्रथमजो वत्सो दक्षिणा सौम्यज्ञश्यामाकम् चरम् वासो दक्षिणा सरस्वते चरम् सरस्वते चरम् विसनो गावो दक्षिणा आग्नेयमष्टाकपालम् निर्भवति सौम्यम् चरुकम् सावित्रम् द्वादशकपालकम् सारस्वतम् चरम् पौष्णम् चरम् मारुतकम् सप्तकपालम् वैश्वदेवी मामिक्षाम् द्यावा पृथिव्यमेककपालम् ऐन्द्राग्नमेकादशकपालम् मारुते मामिक्षाम् वारुणे मामिक्षाम् कायमेककपालम् प्रघास्याने हवामहे मरुतो यज्ञवाहसः करम्भेन सजोषसः मोषो न इन्द्रपृत्सु देवास्तु स्मते सुष्मिन्न मया महेह्यस्य मेधुषो यव्या अविष्मतो मरुतो वन्दते गीः यद्ग्रामे यदरण्ये यत्सभायाम् यदिन्द्रिये यच्छोद्रे यदर्येणश्च कृमा वयम् यदेकस्याधिधर्मणि तस्या वयजनमधि स्वाहा। अक्रम् कर्म कर्म कृतः सह वाचामयो भुवा। देवेभ्यः कर्म कृत्वा स्तम् प्रेतसुदानवः। अग्नयेनीकवते पुरोणाशमष्टाकपालम् निर्वपति साककम् सूर्येणाद्यतामरुद्भ्यः सान्तपरेभ्यो मध्यन्दिने चरम् मरुद्भ्यो गृहमेधिभ्यः सर्वासाम् युद्धे सायम् चरम् पूर्णादर्विपरापत सुपूर्णा पुनरापत। वस्नेव विक्रीणावहाविधमूर्जगुंशतक्रतो देहि मे ददामि ते निमेधे विनिते दधे निहारमिन्निमे हरा निहारन्निहरामि ते। मरुद्भ्यः क्रीडेभ्यः पुरोडाशकम् सप्तकपालम् निर्वपति साककम् सूर्येणाद्यताग्नेयमष्टाकपालम् निर्वपति सौम्यम् चरकम् सावित्रम् द्वादशकपालकम् सारस्वतम् चरम् पौष्टम् चरमैन्द्राग्नमेकादशकपालमैन्द्रम् चरम् वैश्वकर्मणमेककपालम्। सोमाय पितृमते पुरोडाशकम् षट्कपालम् निर्वपति पितृभ्यो परिहितभ्यो धानाः पितृभ्योऽग्निष्वास्तेभ्यो हिमान्याये दुग्धे मन्थमेतत्ते तथगे दत्त्वा मन्वे दत्ते पितामह प्रपितामहगे दत्त्वा मन्वत्र पितरो यथा भागम् मन्दध्वगम् सुसन्दृशम् द्वा वयम् मघवन्मन्दिषीमहि। प्रणोनम् पूर्णबन्धुरस्तुतो याधिवशागुम् मनो दोजान्विन्दते हरी। अक्षन्नमी मदन्तह्यव प्रिया अधूषता अस्तोषतः स्वभानभो विप्राणविष्ठयामती। दोजान्विन्द्रते हरी। अक्षम् पितरो मे मदन्त पितरोति तृपन्त पितरो मे मृजन्त पितरः परेत पितरः स्वाम्या गम्भीरैः पतिभिः पूर्व्यैः। अथा पितरेम् सुविदत्रागम् अपीतयमेन ये सधमादम् मदन्ति। मनोन्वाहुवामहे नाराशकुंसेन स्तोमेन पितॄणाम् च मन्मभिः। आनवेतु मनः पुनः कृत्वे दक्षाय जीवसे। योक्ष सूर्यम् दृशे पुनर्नः पितरो मनो ददातु दैव्योजनः। जीवम् रातकुं सचेमहि। यदन्तरिक्षम् पृथिवीमुदद्यान्यन्मातरम् पितरम् वाजिहिगुम् सीमा। अग्निर्वादस्पादेन सोगारिहपत्यः प्रमुञ्चतु यानि च कर्म करोतु मामनेन सम्। प्रतिपूर्णमेककपालान् निर्वपत्येकमतिरिक्तम् यावन्तो गृह्यास्मस्तेभ्यः कमकरम् पशूनागुम् शर्मासि शर्म यजमानस्य शर्म मे यच्छैक एव रुद्रो न द्वितीयाय तस्थ आहुस्ते रुद्रवसस्तञ्जुषस्वैषते रुद्रभागः सहस्रश्राम्बिकजातञ्जुषस्व भेषजम् धवेश्वाय पुरुषाय भेषजमसो अस्मभ्यम् भेषजगुम् सुभेषजम् यथा सति। सुखम् मेधाय मेष्या अवाम्बरुद्रपतिमह्यवदेवन्त्यम्बकम्। यथा न श्रेयसकरद्यथा नो वस्य सकरद्यथा नः पशुमदकरद्यथा नो व्यवसाययात्। त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृधाय। एष ते रुद्रभागस्थम् जुषस्पतेन वदेन परोमूषमतो देह्यपतधन्वापिनागहस्तः तृप्तिवासाः। ऐन्द्राग्रम् द्वादशकपालम् वैश्वदेवम् चरमिन्द्राय सुनासीराय पुरोडाशम् द्वादशकपालम् वायव्यम् पयः सौर्यमेककपालम् द्वादशकवगुंसेनम् दक्षिणाग्नेयमष्टाकपालम् निर्वपति रौद्रम् गावीधृतम् चरमैन्द्रम् दधिवारुणम् यममयम् चरम् महिनेधेनम् दक्षिणाये देवाः पुरःसरोऽग्निनेत्रा दक्षिणसदो यमनेत्राः पश्चात्सदस्य पितृनेत्रा उत्तरसदो वरुणनेत्रा उपरिषदो बृहस्पतिनेत्रा रक्षोहनस्तेन पान्तु तेनो वन्तु तेभ्यो नमस्तेभ्यः स्वाहा। समूढगुम् रक्षः सन्दग्धगुम् रक्ष इदमहगुम् रक्षोऽभिसन्दहाम्यग्नये रक्षोऽग्ने स्वाहा। यमाय सवित्रे वरुणाय बृहस्पतये बृहस्पते रक्षोऽग्ने स्वाहा। वृष्टिबाहीरथो दक्षिणा देवस्य सवितुः प्रसवे बाहुभ्याम् ओष्णाहस्ताभ्यागम् रक्षसो वधम् जुहोमि हदगम् रक्षो वधिष्म रक्षो यद्वस्ते तद्दक्षिणा धात्रे पुरोडाशन्वादशकपालम् निर्वपत्यनुमत्ते चरुगम् राकायै चरुगम् सिनीबाल्ये चरुम् कुक्वै चरुम् मिथुनौ गावो दक्षिणाज्ञा वैष्णवमेकादशकपालम् निर्वपत्येन्द्रा वैष्णवमेकादशकपालम् वैष्णवन्त्रिकपालम् वा मनोमही दक्षिणाग्ने सोमीयमेकादशकपालम् निर्वपतीन्द्रा सोमीयमेकादशकपालकम् सौम्यम् चरम् दक्षिणा सोमा पौष्टम् चलम् निर्वपत्येन्द्रा पौष्टम् चलम् पौष्टम् चलग्श्यामो दक्षिणा वैश्वानरम् द्वादशकपालम् निर्वपति हिरण्यम् दक्षिणा वारुणम् यमयम् चरुमश्वो दक्षिणा बार्हस्पत्यम् चलम् निर्वपति ब्रह्मणो गृहेऽधिति पृष्ठो दक्षिणैन्द्रमेकादशकपालकम् राजन्यस्य गृहर्षभो दक्षिणादित्यम् चलम् महिष्ये गृहे धेनुर्दक्षिणानिरृतम् चलम् परिवृत्ते गृहे कृष्णानाम् व्रीहीणान्नकनिर्भिन्नम् कृष्णाकूटा दक्षिणाग्नेयमष्टाकपालकम् सेनान्यो गृहे हिरण्यम् दक्षिणा वारुणम् दशकपालकम् सूतस्य गृहे निरस्तो दक्षिणा मारुतगुम् सप्तकपालम् ग्रामण्यो गृहे पृष्ठ्यर्दक्षिणा द्वादशकपालम् क्षत्तुर्गृहोपलब्धस्तो दक्षिणा श्रीनन्दिकपालकम् सङ्ग्रहेतुर्गृहे सवाद्यौ दक्षिणा पौष्टम् भागधुरस्य गृहे श्यामो दक्षिणा रौद्रम् गावेधुरम् चरमक्षा पापस्य गृहे दक्षिणेन्द्राय सूत्राम्ने पुरोराशमेकादशकपालम् प्रतिनिर्वपतेन्द्रायागुम् होमचेयन्नो राजा वृत्रः राजा भूत्वा वृत्रम् बध्यान्मयेन्द्रावायः भवति श्वेतायै श्वेतवत्सायै दुग्धे स्वयम् मूर्ते स्वयम् अधिराज्याश्वत्थे पात्रे दुःसक्तौ स्वयमपन्नायै शाखायै कर्णागश्च तण्डुलान् विचिनयाद्ये कर्णाः स्वयो ये कर्णाः साज्ये मैत्र स्वयम् कृता वेदिर्भवति स्वयम् दिनम् बर्हिः स्वयम् कृतयुग्मस्यैव श्वेता श्वेतवत्सा दक्षिणा अग्ने गृहपदरे पुरोडाशमष्टाकपालम् निर्वपति कृष्णानाम् विलीनागुम् सोमाय वनस्पतये श्यावागम् चलगुम् सवित्रे प्रथमाय पुरोडाशम् द्वादशकपालमाशूनाम् व्रीहीनागुम् रुद्राय पशुपतये कावेधुकम् चलम् बृहस्पतये नैवारम् चलमिन्द्राय ज्येष्ठाय पुरोडाशमेकादशकपालम् महाव्रीहीनाम् मित्राय सत्यायाम्बानाम् चलम् वरुणाय धर्मपदये यमयम् चलगुम् सविता त्वा प्रथमानागुम् सुपदामग्निर्गृहपतीनागुम् सोभवनस्पतीनागुम् रुद्रपशूनाम् बृहस्पतिर्वाजामिन्द्रो ज्येष्ठानाम् मित्रः सत्यानाम् वरुणो धर्मपतीनाम् ये देवा देवसुमस्थत इममामुष्याय नमनमित्राय सुमध्वम् महते क्षत्राय महत आधिपत्याय महते जानराज्याय एतवो भरता राजा सोमोऽस्माकम् ब्राह्मणानागुम् राजा प्रचित्यन्नाम राज्यमधाय स्वान्तनुकम् वरुणो अधिष्य मित्रस्य व्रत्या अभूमामन्महि महतऋतस्य नाम सर्वे व्राता वरुणस्य भूवन्निमित्रये वैरराजिमताधीरसोषुदन्त यज्ञया विमानन्नः क्रमोऽधि विष्णो क्रान्तमसि विष्णोर्विक्रान्तमसि अर्थेतस्थापाम् बलिर्हिविषास्योर्मे वृषसेनोऽधिवितलक्ष्यवस्थ मरुतामोदस्थ सूर्यवर्चतस्थ सूर्यत्वजतस्थ मान्दास्थवाशास्थशक्परीस्थ विश्वभृतस्थ जनभृतस्थाग्नेस्तेजस्यास्थापामोषधीरागुमृतस्थापो देवेर्मधुमतीर्गृह्णन्नोर्जस्वतीराजसूयालचितानाः। याभिर्मित्रावरुणामभ्यकिञ्चनयाभिरिन्द्रमनयन्नत्यरादेः राष्ट्रदास्थ राष्ट्रम् दत्त स्वाहा राष्ट्रदास्थ राष्ट्रममुष्मै दत्त देवेरापः सम्मधुमतेर्मधुमतेभिसृज्यध्वम् महिवर्चः क्षत्रियाय वन्वाना अनाधृष्टाः शीलतोर्जस्वतेर्महिवर्चः क्षत्रियाय दधतीरनिभृष्टमसि वाचो बन्धुस्तपोजाः सोमस्य धात्रमसि शुक्रावः शुक्रेणोत्मनामि चन्द्राश्चन्द्रेणामृता अमृतेन स्वाहा राजसूयाय जितानाः अथमारोर्जगेतानभिष्टावस्युवसानः स्वस्त्यासुचक्रे वरुणः स्वतस्थमपागुं शिशुं मातृतमाः सन्तः क्षत्रस्योल्पमसि क्षत्रस्य योनिरस्याविन्न अग्निर्गृहपतिराविन्न इन्द्रो वृद्धश्रवा आविन्नः पूषा विश्ववेदा आविन्नो मित्रावरुणावृता वृथा वाविन्ने द्यावा पृथिवी धृतव्रते आविन्ना देव्यतिर्विश्वरूप्याविन्नो यमसा वामुष्यायणोऽस्याम् विश्वस्मिन् राष्ट्रे महते क्षत्राय महत आधिपत्याय महते राज्याय एतवो भवता राजा सोमोऽस्माकम् ब्राह्मणानागुम् राजेन्द्रस्य वज्रोधिमात्रभ्यस्तयायम् वृत्रम् वध्याच्छत्रुबाधनास्थपातमा प्रत्यञ्जम् पादमादिर्यञ्च मन्वञ्चम् मापाददिग्भ्यो मापादविश्वाभ्यो मानाष्ट्राभ्यः पादहिरण्यवर्णामुषताम् विलोके यस्थो नामुदितौ सूर्यस्यारोहणम् वरुणमित्रगर्भम् रक्षासामदितिन्दितिम् च समिधमातिष्ठगायत्रे त्वा छन्दसामवदत्स्तोमोऽसन्दरगुम् सामार्यर्देवता ब्रह्मद्रविणमुग्रामातिष्ठदृष्टत्वा छन्दसामवतु पञ्चदशस्तोमो बृहत्सामेन्द्रो देवता क्षत्रम् द्रविणम् विराजमातिष्ठ जगते त्वा छन्दसामवतु सप्तदशस्तोमो वै रूपगुम् साममरुतो देवता विद्रविणमुदीतिमातिष्ठानुष्टुत्वा छन्दसा सामवत्येकविपुंसस्तोमो वै राजगुं साममित्रावरुणौ देवतावनन्द्रविणमूर्ध्वामातिष्ठपङ्क्तिस्त्वा छन्दसामवदृणवत्रयत्रिपुंसौ स्तोमो शाक्वरैवते सामने बृहस्पतिर्देवतावच्चो द्रविणमेतृम् चान्यादृम् चैतादृम् च प्रतिदृम् च मितश्च संमितश्च सभराः शुक्रज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च ज्योतिष्मागिश्च सत्यश्च तवास्तात्यगुंहाः अग्नये स्वाहा सोमाय स्वाहा सवित्रे स्वाहा सरस्वत्यै स्वाहा भूष्णे स्वाहा बृहस्पतये स्वाहेन्द्राय स्वाहा घोषाय स्वाहा श्लोकाय स्वाहा पुंसाय स्वाहा भगाय स्वाहा क्षेत्रस्य पतये स्वाहा पृथिव्यै स्वाहान्तरिक्षाय स्वाहा दिवे स्वाहा सूर्याय स्वाहा चन्द्रमसे स्वाहा नक्षत्रेभ्यः स्वाहा स्वाहा उषधीभ्यः स्वाहा वनस्पतिभ्यः स्वाहा चराचरेभ्यः स्वाहा परिप्रवेभ्यः स्वाहा सरीसृपेभ्यः स्वाहा सोमस्य त्रिशितसितमेव मे त्रिषद्भूयाधमुदमसि मृत्योर्मा पाहि दिव्योन्मा पाह्यवेष्टादम् दशोकानिरस्तन्नमुचे शिरः सोमो राजा वरुणो देवाधर्मसुवष्टये ते ते वाचगुम् सुवन्तान् ते ते प्राणगुम् सुवन्तान् ते ते चक्षुः सुवन्तान् ते ते श्रोत्रगुम् सुवन्तागुम् सोमस्य त्वाद्युम्नेनाभिषिञ्चाम् यज्ञेस्तेजसा सूर्यस्य वर्चसेन्द्रस्येन्द्रियेण मित्रावरुणयोर्वीर्येण मरुतामोजसा क्षत्राणाम् क्षत्रपतिरस्य दिवस्पायि समाववृत्रन्न जरागुदीजीरयम् बुद्धियमनुसञ्च स्ताः पर्वतस्य वृषभस्य पृष्ठेनावश्चरन्ति स्वशिचर्यानाः रुद्रयत्ते क्रये परन्नाम तस्मै हुतमसि यमेष्टमसि प्रजापतेन त्वजेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुगमस्तन्नो अस्तु वयज्ञस्यामपदयोरगीनाम्। इन्द्रस्य वज्रो दिवाग्रघ्नस्त्वजायम् वृत्रम् वध्यान् मित्रावर्णयोस्त्वा प्रशास्त्रा प्रशिरायुनज्यज्ञस्य योगेन विष्णोः क्रमोऽधिविष्णोः क्रान्तमधिविष्णोर्विक्रान्तमधि मरुताम् पृथवेदेशमाप्तम् मनः समहमिन्द्रियेण वीर्येण पशूनाम् मन्युरश्रितमेव मे मन्यर्भूयान्नमो मात्रे पृथिव्यैवाहम् मातरम् पृथिवीम् माता पृथिवीहिगुं देयरस्यायुरस्यायुर्मेधेत्योर्जस्योर्जम् मेधेहियुङ्गसि वर्चोऽधिवर्चो मयिधे यज्ञये गृहपदये स्वाहा सोमाय वनस्पतये स्वाहेन्द्रस्य बलाय स्वाहा मरुतामोजसे स्वाहा हगुंसुचिदद्वसुरन्तरिक्षसद्धोता वेदिशदतिथिर्दुरो न सते बृहद्वरसदृतसद्योपसदब्जा गोचारितजा अद्रिजाहृतम् बृहते मित्रोऽसि वरुणोऽसि समहम् विश्वैर्देवैः क्षत्रस्य नाभिरति क्षत्रस्य योनिरति स्योनामासीदसुषदामासीदमात्वाहिगुंसेन्मामाहिगुंसेन्द्रिरसादधृतव्रतो वरुणः पस्त्यास्वासाम् राज्याय सुक्रतो ब्रह्मा तगुम् राजन् ब्रह्मासि सवितासि सत्यसभो ब्रह्मा तगुम् राजन् ब्रह्मासीन्द्रोऽसि सत्यौजा ब्रह्मा तगुम् राजन् ब्रह्मासि मित्रोऽसि सुशेभो ब्रह्मा तगुम् राजन् ब्रह्मासि वरुणोऽसि सत्यधर्मेन्द्रस्य वज्रोऽसि वार्त्रभ्यस्तेन मे रध्यदिशो विजयगुम् राजा भूत्सुश्लोका। सुमङ्गला। सत्यराजा। अपान्नत्रे स्वाहोर्जोनत्रे स्वाहाग्ने गृहपदये स्वाहा आग्नेयमष्टाकपालम् निर्वपति हिरण्यम् दक्षिणासारस्पदम् चरम् वत्सधरे दक्षिणासावित्रम् द्वादशकपालमबद्धस्तो दक्षिणा पौष्णम् चरुद्रश्यामो दक्षिणाभारगस्पत्यम् चरगुंसितिपृष्ठो दक्षिणैन्द्रमेकादशकपालमृषभो दक्षिणाभारणम् दशकपालम् महानिरस्तो दक्षिणा सौम्यम् चरम् बभ्रुर्दक्षिणा बाष्पमष्टाकपालकम् शुण्ठो दक्षिणा वैष्णवन्त्रिकपालम् वा मनो दक्षिणा सद्यो दीक्षयन्ति सद्यः सोमम् क्रीणन्ति पुण्डरिश्रिताम् प्रयच्छति दशभिर्वत्सधरैः सोमम् क्रीणाति शर्वेयो भवति शतम् ब्राह्मणाः पिबन्ति सप्तदशग्रस्तोत्रम् भवति प्राकाशावध्वर्यवे ददाति स्मृतिमुद्गात्रे रुक्मगुंहोत्रे स्वम् प्रस्तोदप्रतिहत्रभ्याम् द्वादशपष्ठौ हि ब्रह्मणे वशाम् मेत्रावरुणाय रभम् ब्राह्मणा शकुंसिने वाससीनेष्टाहोतृभ्याजस्तूर्यवाजितवच्छा वाकायानद्वाहमग्नेधे भार्गवो होता भवति श्रायन्तीयम् ब्रह्मसामम् भवति वारवन्दीयमग्निष्टोमसोमकम् सारस्वतीरपो गृह्णाति। आग्नेयमष्टाकपालम् निर्भवति हिरण्यम् दक्षिणैन्द्रमेकादशकपालमृषभो दक्षिणा वैश्वदेवम् जलम् विसङ्गे पष्ठौ हि दक्षिणा मैत्रावरुणी मामिक्षाम् वसा दक्षिणा बार्हस्पत्यम् जलगुंसिति पृष्ठो दक्षिणादित्याम् मधुहाम् गर्भिणी मालभते मारुतीम् वृष्टिम् पष्ठौ हि मस्विभ्याम् पूर्णे पुरोडाशम् द्वादशकपालम् निर्भवति सरस्वते सत्यवाचे जलगुं सवित्रे सत्यप्रथवाय पुरोडाशम् द्वादशकपालन्ति सधन्वगुं शुष्कधिर्दक्षिणा। आग्नेयमष्टाकपालम् निर्वपति सौम्यम् चलगुं सावित्रम् द्वादशकपालम् बार्हस्पत्यम् चलम् द्वाष्टमष्टाकपालम् वैश्वानरम् द्वादशकपालम् दक्षिणारसवाहनबाहो दक्षिणासारस्वतम् चलम् निर्वपति पौष्णम् चलम् मैत्रम् चलम् वारुणम् चलम् क्षेत्रपत्यम् चलमादित्यम् चलमुत्तरारसवाहनबाहो दक्षिणा। स्वाद्वीन्वा स्वादुना देव्राम् देवेनामृतमृतेन सृजामि सगं सोमेन सोमोऽस्यभ्याम् पच्यस्व सरस्वती वच्यस्वेन्द्राय सुत्राम्ने पच्यस्व पुनातु ते परिस्रुतकं सोमकं सौर्यस्य दुहिता बालेन शश्वतातना बायः पोतः पवित्रेण प्रत्यङ् सोमो अतिद्रुतः इन्द्रस्य यज्ञः सखा कुविदङ्गयवमन्तो यवञ्चिद्यथा तान्त्यनुपूर्वम् वियूय विहेहैषाम् कृत भोजनानि ये बर्हिषो नमो वृत्तिम् न जग्मुः आश्विनम् धूम्रमालभते सारस्वतम् मेषमैन्द्रमृषभमैन्द्रमेकादशकपालम् निर्वपतितामित्रम् द्वादशकपालम् वार्णम् दशकपालम् सोमप्रतीकाः पितरस्त्रप्रथमणवा दक्षिणा अग्नाविष्णोपहितद्वाम् महित्वम् वेदम् घृतस्य गुह्यानि नाम दमे दमे सत्त्वरत्ना दधाना प्रतिवान् जिह्वा घृतमाचरण्येन अग्नाविष्णो महिधाम प्रियम् वाम् वेदो घृतस्य गुह्याजुषाणा दमे दमे सुष्टुतेर्वावधाना प्रतिवान् जिह्वा घृतमुच्चरण्येन प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामविद्यवतो आनो दिवो बृहतः पर्वतादा सरस्वती यजतादन्तु यज्ञम् हवन् देवी जुषाणा घृताची शक्मः नो वाचमुषती शृणोतु बृहस्पते जुषस्वनो हव्यानि विश्वदेव्या रास्वरत्नानि दाशुषे देवा पित्रे विश्वदेवाय वृष्णे यज्ञेर्विधे मनवसा हविर्भिः बृहस्पते तु प्रजा वीरवन्तो वयज्ञस्यामपदयोरहीणाम् बृहस्पते अतियसर्यो अर्हाद्युमद्विभाजिकृतुवज्जनेषु यद्वेदयच्छवदत्तप्रजातस्मादुद्रविणम् देहि चित्रम् आनो मित्रावरुणाधृतेर्गव्योतिमुक्षतम् मध्वारजागुंसि सुक्रतु प्रभाहवासिसृतम् जीवसेन आनो गव्योतिमुक्षतम् घृतेन आनो जने श्रवयतम् युवानः श्रुतम् मे मित्रावरुणाः वेम अग्निम् वः पूर्व्यम् गिरा देवमीडे वसूनाम् सपर्यन्तः पुरप्रियम् मित्रम् न क्षेत्रसाधसम् भक्षो देववतो रथः शूरो वा मृत्सुकासुचित् देवानाम् यजमान इयक्षत्यभेदयज्वनो भुवत् न यजमानरिष्यसि न दुन्वाननदेवयो असदत्र सुवीर्यमुदत्यथाश्वश्रियम् न कृष्णम् कर्मणा न सन्न प्रयोषन्न योषति उपक्षरन्ति सिन्धवो मयो भुवयीजानम् च यक्ष्यमाणम् च धेनवः प्रणन्तम् च पपुलम् च श्रवस्य वो घृतस्य धारापयन्ति विश्वतः सोमारुद्राविबृहतम् विषूजीवमेवाजानो गयमाविवेश आरेवाधेधान्निर्णितिम् पराजैः कृतम् चिरेण प्रमुक्तमस्मत् सोमारुद्रायवमेतान्यस्मे विश्वातनोषु भेषजानि धत्तम् अवश्यतम् मुञ्चतम् यन्नो अस्ति तनोषु बद्धम् कृतमेनो अस्मत् सोमापूषणा जननारयीणाम् जनना दिवो जनना पृथिव्याः जातो विश्वस्य भुवनस्य गोपो देवा अकृण्वन्नमृतस्य नाभिम् इमौ देवो जायमानो जुषन्ते मौतमागुंसि गुहतामजुष्टा आभ्यामिन्द्रः पक्वभावाः सन्तः सोमापूषभ्याम् जनदुस्त्रियासु। इति प्रथमकाण्डः समाप्तः। द्वितीयकाण्डः प्रारम्भः। ॐ। श्वेतमालभेतभूतिकामो वायुर्वे क्षेपिष्ठा देवता वायुमेव स्वेन भागधेयेनापधावति स एवैनम् भूतिम् गमयति भवत्येवातिक्षिप्रा देवतेत्याहुस्सैनमीश्वरा प्रदहयेत्येतमेव सन्दम् वायवे नियुत्वदालभेदयुद्वा अस्य धृतिर्धृत एव भूतिमुपैत्यप्रदाहाय भवत्येव वायवे नियुत्वदालभेदग्रामकामो वायुर्वा इमाः प्रजानस्योदाने नीयते वायुमेव नियुत्वन्दग्स्वेन भागधेयेनोपधावति स एवास्मै प्रजानस्योदाने यच्छति ग्राम्येव भवति नियुत्पदे भवति ध्रुवा एवास्मा अनवगाः करोति वायवे नियुत्पदालभेद प्रजाकामः प्राणो वै वायुरपानो नियुत्प्राणापानौ खलु वा एतस्य प्रजाया अपक्रामतो योनं प्रजायैषन् प्रजान्न विन्दते वायुमेव नियुत्पन्तग्स्वेन भागधेयेनोपधावति स एवास्मै प्राणापानाभ्याम् प्रजाम् प्रजनयति विन्दते प्रजाम् वायवे नियुत्वदालभेदज्योगामयावे प्राणो वै वायुरपानो नियुत्प्राणापानौ खलु वा एतस्मादपक्रामतो यस्य ज्योगामयति वायुमेव नियुत्वन्तग्स्वेन भागधेयेनोपधावति स एवास्मिन् प्राणापानौ दधात्युदयतीतासुद्भवति जीवत्येव प्रजापतिर्वायुमेकाधेत् स्वकामयत प्रजाः पशून् सृजेयेति स आत्मनोपपामुदक्षिदत्तामग्नौ प्रागृह्णात्तदोजस्तो परस्तमभवत्तग्स्वायै देवताया आलभत ततो वै स प्रजाः पशून् सृजत यः प्रजाकामः पशुकामः स्यात् स एतम् प्राजापत्यमजन्तो परमालभेद प्रजापतिमेव स्वेन भागधेयेनोपधावति स एवास्मै प्रजाम् पशून् प्रजनयति यक्ष्मशृणस्तत्पुरुषाणागुम् रूपम् यत्तो परस्तदश्वानाम् यदन्यतो दन्तर्गभाङ्यदव्यायिव शफास्तदवीनाम् यदजस्तदजानामेतावन्तो वै ग्राम्याः पशवस्तान् रूपेणैवावरुन्धे सोमापौष्णम् वैदमानभेदपशुकामो द्वौ वा अजायैस्तनो नानैव द्वावभिजायेते वोर्जम् पुष्टिम् तृतीयः सोमाभूषणावेव स्वेन भागधेयेनोपधावति तावेवास्मै पशून् प्रजनयतः सोमो वै रेतोधाः पूषा पशूनाम् प्रजनयिता सोम एवास्मै रेतो दधाति पूषा पशून् प्रजनयत्यौदुम्बरयोपभवत्योर्ग्वाउदुम्बरौर्पशवूर्जैवास्मावोर्जम् पशूनवरुन्धे प्रजापतिः प्रजा असृजता अस्मात् सृष्टाः पराचीरायन्ता वरुणमगच्छन्तान्वैताः पुनरयाच तथा अस्मै न पुनरदधात् स्वाब्रवीवरं स्वासमे पुनर्देहीजितासाम् वरमालभरसकृष्ण वरुणगृहीतः स्यात् स एतम् वारुणम् कृष्णमेकशितिपादमालभेद वरुणमेव स्वेन भागधे येनोपधावति स एवैनम् वरुणपाशान् मुञ्चति कृष्ण एकशितिपाद् भवति वारुणोऽस्येन देवतया समर्थे सुवर्भानुरासुरस्योर्यन्तमसा विध्यत्तस्मै देवाः प्रायश्चित्तिमयच्छन्दस्य यत्प्रथमन्तमोपाघ्नम् सा विष्णाविरभवद्यद्वितीयकुं सा फल्गुनी यत्तृतीयकुं सा बलक्षीयभ्यस्तादपाक्रन्दम् सा गर्वसा समभवत्ते देवा अब्रुवन् देव पशुर्वा अयगुं समभूत् कस्मा इममालप्स्यामह यच्च सवेतर्ह्यल्पा पृथिव्या शीतजाता ओषधयस्तामगिम् वशामादित्येभ्यः कामाया लभन्त ततो वा अप्रसद पृथिव्यजायन्तौषधयो यः कामयेत प्रत्यय पशुभिः प्रप्रजया जायेतामगिम् वशामादित्येभ्यः कामाया लभेतादित्यानेव कामभक्तिस्वेन भागधेयेनोपधावति तयेवैनम् प्रथयन्ति पशुभ्यः प्रजया जनयन्त्यसावादित्यो नव्यरोचत तस्मै देवाः प्रायश्चित्तिमैच्छन् तस्मादेतामनसा आलभन्ताग्नेये कृष्णम् देवे पुंसकम् हितामैन्द्रे श्वेताम् बार्हस्पत्यान्ताभिरेवास्मिन् वृतमदधर्यो ब्रह्मवर्चसकामस्यात् तस्मादेतामनसा आलभेताग्नेयेम् कृष्णग्रीवे पुंसकम् हितामैन्द्रे श्वेताम् बार्हस्पत्यामेतामेव देवतास्वेन भागधेयेनोपधावति ता एवास्मिन् ब्रह्मवर्चसं दधति ब्रह्मवर्चस्येव भवति वसन्ता प्रातराग्नेये कृष्णग्रीवीमालभेदग्रेष्मे मध्यन्दिने सगुंहितामैन्द्रे पुंसरद्यपराह्णे श्वेताम् बार्हस्पत्यान्द्रेणि वा आदित्यस्य तेजागुंसि वसन्ता प्रातर्ग्रेष्मे मध्यन्दिने शरद्यपराह्णे यावन्देव तेजागुंसितान्येवावरुन्धे संवत्सरम् पर्यालभ्यन्ते संवत्सरो हि ब्रह्मवर्चसस्य प्रदाता संवत्सर एवास्मै ब्रह्मवर्चसम् प्रयच्छति ब्रह्मवर्चस्येव भवति गर्भिणयो भवन्ति प्रियम् वै गर्भ इन्द्रियमेवास्मिन् दधति सारस्वती मेधीमालभेदीश्वरो वाचोपदितोः सन्वाचन्नवदेद्वाग्वै सरस्वती सरस्वतीमेवस्तेन भागधेयेनोपधावति सैवास्मिन् वाचम् दधाति प्रवदिता वाचो भवत्यपन्नदति भवति तस्मान्मनुष्याः सर्वाम् वाचम् वदन्त्याज्ञेयम् कृष्णग्रीवमालभेद सौम्यम् बभ्रुञ्जोगामयाग्निम् वा एतस्य शरीरम् गच्छति सोमकुम् रसो यस्य ज्योगामयत्यग्नेरेवास्य शरीरम् निष्केनाति सोमाद्रसमुदयतीतासुर्भवति जीवत्येव सौम्यम् बभ्रुमालभेदाज्ञेयम् कृष्णग्रीवम् प्रजाकामः सोमो वैरेतोधा अग्निः प्रजानाम् प्रजनयिता सोम एवास्मै रेतो दधात्यग्निः प्रजाम् प्रजनयति विन्दते प्रजामाज्ञेयम् कृष्णग्रीवमालभेद सौम्यम् बभ्रं यो ब्राह्मणो विद्यामनोक्षणविरोचयज्ञेयो भवति तेन एवास्मिन् तेन दधाति यत् सौम्यो ब्रह्मवर्चसं तेन कृष्णग्रीवाज्ञेयो भवति तम एवास्मादवहन्ति श्वेतो भवति ऋतमेवास्मिन् दधाति बभ्रः सौम्यो भवति ब्रह्मवर्चसमेवास्मिन् दृशिम् दधात्याज्ञेयम् कृष्णग्रीवमालभेद सौम्यम् बभ्रुमाज्ञेयम् कृष्णग्रीवम् पुरोधायागस्पर्धमानाज्ञेयो वै ब्राह्मणः सौम्यो राजन्योभितः सौम्यमाज्ञेयो भवतस्तेजसैव ब्रह्मणो भयतो राष्ट्रम् परिगृह्णात्येकथा समावृन्ते पुरयेनम् दधते। देवासुरायेषु लोकेष्वस्पर्धम् दधयेतम् विष्णुर्वामनमपश्यत्यग्निस्वायै देवताया आलभत ततो वै स इमान् लोकानभ्यजयद्वैष्णवम् वामनमालभेद स्पर्धमानो विष्णुरेव भूत्वेमान् लोकानभिजयति विषमालभेद विषमायिव हीमे लोकाः समर्थ्या इन्द्रायमन्युपदे वनस्पते नामम् प्रासङ्गमालभेद सङ्ग्रामेण इन्द्रियेण वै मन्यथा मनसा सङ्ग्रामम् जयतीन्द्रमेव मन्युमन्तम् मनस्पन्दस्वेन भागधेयेनोपधावति स एवास्मिन्निन्द्रियम् मन्यम् मनो दधाति जयति सकम् सङ्ग्राममिन्द्राय मरुत्पदे पृष्टिसक्षमालभेद ग्रामगाम इन्द्रमेव मरुत्पन्दस्वेन भागधेयेनोपधावति स एवास्मै स जातान् प्रयच्छति ग्राम्येव भवति यदृषभस्तेनैन्द्रो यत्पृष्टिस्तेन मा। मारुतः पश्चात्पश्चिसच्छो भवति पश्चादन्ववधायिने मेवास्मे विशङ्करोति सौम्यम् बभ्रुमालभेतान्नगावः सौम्यम् वा अन्नगुं सोममेव स्वेन भागधेयेनोपधावति स एवास्मा अन्नम् प्रयच्छत्यन्नाद एव भवति बभ्रुर्भवत्येतद्वा अन्नस्य रूपगुं समर्ध्ये सौम्यम् बभ्रुमालभेदयमलगुं राज्याय सन्तगुं राज्यन्नोपनमे सौम्यम् वै राज्यम् सोममेव स्वेन भागधेयेनोपधावति स एवास्मै राज्यम् प्रयच्छत्युपैनकम् राज्यन्नमति बभ्रुर्भवत्येतद्वै सोमस्य रूपगुं समर्ध्यान्द्राय वृत्रतुरेण लामम् प्रासङ्गमालभेदघटस्ये प्रतिष्ठा कामः पाप्मानमेव वृत्रम् तीर्त्वा प्रतिष्ठाम् गच्छतीन्द्रायाभिमादिघ्नेन लामम् प्रासङ्गमालभेदयः पाप्मना गृहीतस्यात् पाप्मा वा अभिमादिरेन्द्रमेवाभिमादिघस्तेन भागधेयेनोपधावति स एवास्मात् पाप्मानमभिमादिम् प्रणुत इन्द्राय वज्रिणे ललामम् प्रासङ्गमालभेदयमलगम् राज्याय सन्तकम् राज्यन्नापणमेदिन्द्रमेव वज्रिणग्स्तेन भागधेयेनोपधावति स एवास्मै वज्रम् प्रयच्छति सरेणम् वज्रो भूत्या इन्धमुपैनकम् राज्यन्नमति ललामः प्रासङ्गो भवत्येतद्वै वज्रस्य रूपं समर्ध्यै।